कलानां गवेषणम् अर्थात शैवतन्त्रे याः 64 कलाः तत्र प्रतिपादिताः सन्ति मन्ये तेषां कलानाम् उपरि कथं गवेषणं भविष्यति अस्मिन् विषये आचार्याः अत्र उपस्थापयिष्यन्ति। ये तावत् शोध छात्राः सन्ति, गवेषकाः सन्ति, मार्गदर्शकाः सन्ति, समेषाम् इत्यत्र महान् उपकारः भविष्यति अत्र नास्ति सन्देहस्य लेशः। इति हेतु व्यासश्री परिवारपक्षतः महोदयानाम् अहं स्वागतं करोमि, तेषां चरणकमलयोः नतिततिः विनिवेदयामि। भवन्तः सर्वे जानन्ति अद्य अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः अत्र सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः ते आनुष्ठानिकरूपेण इदानीं ते स्वागतं करिष्यन्ति। आचार्याः। चतुर्मुखमुखं भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः व्यासश्री परिवारस्य अध्यक्षाः आचार्याः विश्वविदिताः वाग्मिनः कुलपतिप्रवराः हरे कृष्ण शतपथि महाभागाः उपस्थिताः सर्वे वन्दनीयाः आचार्याः। अस्माकं परमं सौभाग्यं यत् व्यासश्री पक्षतः अभिनवः कार्यक्रमः प्रति रविवासरं विधीयते। प्रति रविवासरं कश्चित् अभिनवः संस्कृत सूर्योदयः भवति। भवन्तः कथयिष्यन्ति सूर्योदयः प्रातः भवति, भवताम् अयं व्यासश्री सूर्योदयः अपराह्ने 4:00 कथं भवति? एतदर्थम् अस्माकं सर्वेषां कृते वर्तते नियमः। यतः नियतिकृत नियमरहितां लादैकमयीं अनन्यपरतन्त्राम् एवं भूता स्थितिः अस्माकं नियतिकृत नियमरहिता भवति यं स्थितिः साहित्यस्य यदा प्रातः उदयः भवति अस्माकम् अपराह्ने 4:00 पुनः अपि वैशिष्ट्यं पश्यन्तु। यदि अयं कश्चित् व्यासश्री साप्ताहिक संस्कृत विश्वविद्यालयः भवतु नाम वयं पश्यामः एक विश्वविद्यालयः अस्माकं यत्र केवलं ज्ञानचर्चा अभिनव गवेषणा चर्चा एव भवति। अत्र विश्वविद्यालये अद्य अस्माकं कुलपतिद्वयम् एकस्मिन् विश्वविद्यालये एकः कुलपतिः स्यात्, अत्र द्वयं कथम्? अस्माकम् अध्यक्षपादाः मार्गदर्शकाः आचार्य हरे कृष्ण शतपथि महोदयाः एते एव कुलपतयः। पुनः अस्माकम् अद्य आधारपुरुषाः परमवन्दनीयाः विद्वांसः कुलपतयः सन्ति। कुलपतिद्वयम् एकस्मिन् विश्वविद्यालये यतः नियतिकृतनियमरहिता इति नियमः। एवं वयं पश्यामः अपूर्वोऽयं कार्यक्रमः अस्माकं सर्वेषां कृते परमानन्दप्रदायकोऽस्ति। एवं भूते अभिनवे कार्यक्रमे अस्माकं ये मार्गदर्शकाः निरन्तरं प्रोत्साहदातारः अध्यक्षपादाः आचार्याः हरे कृष्ण शतपथि महोदयाः सन्ति। वन्दनीयाः आचार्याः, प्रारम्भे वयं तेषां स्वागतं कुर्मः। सम्राट स्वरूपा सुरवाक् सुराज्ये जेध्यक्षवर्ज्याः विलसन्ति धन्या सुस्वागतं स्वागतमत्र तेषां सतां हरे कृष्ण महोदयानां। सम्राट स्वरूपा सुरवाक् स्वराज्ये संस्कृत वाङ्मये जे सम्राट स्वरूपाः विलसन्ति। पुनः सर्वेषु कार्यक्रमेषु जे सानन्दं स्वच्छाहं अंशग्रहणं कुर्वन्ति। एवं भूतः धन्याः अस्माकम् आचार्याः अध्यक्षाः अस्य अनुष्ठानस्य। तेषां वयं कार्यक्रमस्य प्रारम्भे नतितति प्रदानपूर्वकं स्वागतं कुर्मः। सम्राट स्वरूपा सुरवाक् सुराज्ये जेध्यक्षवर्ज्याः विलसन्ति धन्या सुस्वागतं स्वागतमत्र तेषां सतां हरे कृष्ण महोदयानां। पुनश्च पश्यन्तु भवन्तः अत्र अस्माकं जे आधारपुरुषरूपेण विराजन्ते आचार्याः प्रह्लाद आर जोशी महोदयाः कुलपतयः कुमार भास्कर वर्म संस्कृत पुरातनाध्ययन विश्वविद्यालयस्य आसाम प्रदेशस्य नलबारी स्थितस्य ते अद्य
अभिनवं विषयं उपस्थापयिष्यन्ति अर्वाचीन विज्ञान दिशा चतुष्षष्टि कलानां गवेषणम् एवं भूतानां कुलपति प्रवराणाम् आचार्याणाम् आधार पुरुषाणां वयं कार्यक्रमे स्वागतं कुर्मः। प्रह्लाद जोशीति सुनाम धन्या लसन्ति देशं प्रति कौलपत्ये सुस्वागतं स्वागतमत्र तेषां कलाधराणां बुधशेखराणाम्। एते भवन्ति कलाधराः। अत्र श्लेषः वर्तते, कलाधरः नाम चन्द्रः। एते चन्द्रस्वरूपः अस्मान् आनन्दं प्रदास्यन्ति। न केवलं एतत् अपितु चतुष्षष्टि कलानां धराः एते, तदर्थम् एते कलाधराः। एवं भूतानां विद्वत् प्रवराणां कुलपति महाभागानाम् आधार पुरुषाणां वयं स्वागतं कुर्मः। प्रह्लाद जोशीति सुनाम धन्या लसन्ति देशं प्रति कौलपत्ये सुस्वागतं स्वागतमत्र तेषां कलाधराणां बुधशेखराणाम्। एवं भूतः यः अभिनवः कार्यक्रमः अस्माकं पुरस्तात् समायाति। अत्र ये भवन्ति बीजभूताः मुख्याः ते भवन्ति अस्माकं बुद्धेश्वर षडङ्गिनः समन्वयकावर्याः। अतः तेषामपि अभिनव प्रचेष्टया निरन्तरोद्यमेन एवं भूतः नवीनः कार्यक्रमः प्रतिरविवासरम् अस्माकं पुरस्तात् समायाति। तेषां वयं स्वागतं कुर्मः। समन्वयक विज्ञानां बुद्धेश्वर षडङ्गिनां सादरं स्वागतं कुर्वे नवदीप्त्या विराजताम्। नवदीप्त्या एते विराजन्ते सर्वदा स्वच्छाहं नवीनान् विद्वत् प्रवरान् आनीय प्रति रविवासरम् अभिनवान् कार्यक्रमान् आयोजयन्ति। इत्यभ्यन्तरे शतकत्रयं कार्यक्रमः निर्विघ्नतया प्रति रविवासरं प्रचलति। तेषां वयं स्वागतं कुर्मः। समन्वयक विज्ञानां बुद्धेश्वर षडङ्गिनां सादरं स्वागतं कुर्वे नवदीप्त्या विराजताम्। पुनश्च वयं पश्यामः अत्र संयोजनां कुर्वन्ति प्रशांत कुमार महोदयाः। तेषां प्रचेष्टया अयं कार्यक्रमः सफलरूपतां धत्ते। अतः तेषां स्वागतं कुर्मः। योजकानां मतिमतां प्रशान्तानां विपश्चितां सस्नेहं स्वागतं कुर्वे शब्दशास्त्रविदान् सताम्। पुनश्च वयं पश्यामः सम्प्रति अनेके विद्वांसः समग्र देशस्य अत्र रुण्डीभूताः सन्ति। प्रतिक्षणं तेषां संख्या अपि वर्धते। सम्प्रति 23 अस्ति, परन्तु कियत्क्षणानन्तरं वयं द्रक्ष्यामः क्रमशः एतेषां संख्या वर्धिष्यते। यतः समग्र देशस्य विद्वत् प्रवरान् एकत्र लब्धुम् अयं कश्चित् अभिनवः अवसरः। अतः एवं भूतानाम् अस्माकं अलंकार रूपाणाम् आचार्य प्रवराणाम् उपस्थितानां विदुषामपि वयं स्वागतं कुर्मः। समग्र देशस्य बुधोत्तमाजे सभास्थलं सम्प्रति मण्डयन्ते सुस्वागतं स्वागतमत्र तेषां श्री व्यासपीठस्य विभूषणानां। व्यासपीठस्य विभूषण स्वरूपाः एते विद्वत् प्रवराः समग्र भारतवर्षस्य विभिन्नेभ्यः कोणेभ्यः समुपस्थिताः सन्ति। तेषां वयं स्वागतं कुर्मः। ते अस्माकं अस्य अनुष्ठानस्य अलङ्कारभूताः। समग्र देशस्य बुधोत्तमाजे सभास्थलं सम्प्रति मण्डयन्ते सुस्वागतं स्वागतमत्र तेषां श्री व्यासपीठस्य विभूषणानाम्। अत्रैव विरमामः। क्रमशः संख्या वर्धते। अतः विदुषां श्रवणे व्याघातं नोत्पादयिष्यामः। अत्रैव विरम्यते। जयतु भारतं, जयतु संस्कृतम्।
वयं कृतकृत्याः आचार्याः भवतां स्वागतशैली अपूर्वा हृदया मनोरमा इत्यत्र नास्ति सन्देहस्य लेशः इति हेतोः व्यासश्री परिवारपक्षतः पुनः एकवारं भवतां चरणकमलयोः सादरं नतिततिः विनिवेदयामि। तर्हि इदानीं सत्पथि महोदयः प्रायशः इदानीं कॉन्फिडेंशियल मीटिंग मध्ये मेसेज कृतं दत् मे बेस्ट विशेष टू अवर ऑर्गनाइजेशन इति, अतः जोशी महोदयानां कार्यक्रमः इदानीं तु भविष्यति, ते मध्ये आगत्य किमपि वदिष्यन्ति। अस्तु अस्तु, तर्हि इदानीं वयं प्रकृतम् अनुसरामः। इदानीं समयः सञ्जातः। इतः पूर्वं मया उक्तम् अस्माकं सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य तत्र कुमार भास्कर वर्मा संस्कृत एंड एन्शियंट स्टडी यूनिवर्सिटी नलवाड़ी आसामतः संयोजिताः सन्ति। आधारपुरुषः प्रह्लाद आर जोशी महोदयः इदानीम् आचार्यः अनुरुध्यन्ते, भवन्तः भवतां विषयम् उपस्थापयन्तु इति। आचार्यः। जयति पराशरसूनुः सत्यवती हृदय नंदनो व्यासः यस्य आस्यकमलगलितं वाङ्मयममृतं जगत्पिबति। नमस्सभायै अत्र उपस्थितेभ्यः सर्वेभ्यः सादरं वन्दनानि समर्पयामि। व्यासश्री नाम्ना यः ज्ञानदीपः प्रज्वालितः वर्षत्रयात् अखंड दीपः एषः प्रज्वलति। अत्र ये कारणीभूताः सन्ति तेभ्यः सर्वेभ्यः नमो वाकं प्रशास्महे। अयं कश्चन महान् कार्यक्रमः ज्ञानदीप कार्यक्रमः अत्र प्रचलति व्यासश्री नाम्ना, अतएव मया आदौ स्तोत्रं वेदव्यासस्य कृतं। जयति पराशरसूनुः सत्यवती हृदय नंदनो व्यासः यस्य आस्यकमलगलितं वाङ्मयममृतं जगत्पिबति। वयं सर्वेपि जानीमः अष्टादश पुराणानां कर्ता सत्यवती सुतः, महाभारतस्य कर्ता, अष्टादश पुराणानां कर्ता सः वेदव्यासः। तस्य नाम्ना एषः ज्ञानदीप कार्यक्रमः प्रचलति। अतः अस्मिन् क्रमे अद्य मम कश्चन अवसरः लब्धः अस्ति। बुद्धेश्वर शृंगी महोदयेन अयं विषयः प्रदत्तः। आधुनिककाले वैज्ञानिक दृष्ट्या अस्माभिः चतुष्षष्टिकलाः इति याः कलाः उच्यन्ते तेषां विषये कथम् अस्माभिः गवेषणं कर्तव्यं, किं वा तत्र गवेषितव्यम् इति विषये अद्य किञ्चिदिव प्रस्तोतुम् इच्छामि। वयं जानीमः कलाः बह्व्यः सन्ति। यदा अस्माभिः अन्वेषणं क्रियते, गवेषणं क्रियते कस्यापि विषयस्य, तत्र अयं क्रमः अस्माभिः अनुसरणीयः, अनुसर्तव्यः भवति। अस्य इतिहासः कः, कदा आरभ्य एतस्य क्रमस्य आरम्भः जातः, तर्हि किम् एताः कलाः वैदिककाले आसन्, उपनिषत्काले आसन्, अनन्तरकाले पुराणकाले, इतिहास रामायण महाभारतकाले आसन्। अस्माकं काव्येषु नाटकेषु संस्कृतसाहित्ये एतेषाम् उल्लेखः अस्ति न वा इति अस्माभिः गवेषणं कर्तव्यं भवति। गवेषणे सर्वदापि क्रोनोलॉजिकल ऑर्डर इति वयं वदामः, नाम ऐतिहासिकक्रमेण अस्माभिः तत्र पौर्वापर्यं चिन्तनीयं भवति। बहुत्र दिनद्वयात् मया किञ्चित् अन्वेषणं कृतं, गवेषणं कृतं। तत्र उच्यते अस्यापि नाम यथा सर्वस्यापि मूलं वेदेषु वयं द्रष्टुं शक्नुमः, तद्वत् कलानाम् अपि आरम्भः बहुकालात् सनातन भारतदेशे बहुकालात् वैदिककालादपि वयं द्रष्टुं शक्नुमः। बह्व्यः कलाः प्राचीनकाले अपि आसन् इति। कालिकापुराणे यद् अस्माकम् असमराज्ये प्रसिद्धम् अस्ति, तत्रापि बहूनां कलानाम् उल्लेखः कृतः वर्तते। वैदिकमन्त्रेषु वयं कलानाम् उल्लेखं द्रष्टुं शक्नुमः। एवमेव तत्र विश्वकर्मा यः आसीत्, यः अभियन्ता इति वयं वदामः, तस्यापि इंजिनियरिंग कला अथवा इंजिनियरिंग साइंस यद् आसीत्, आर्किटेक्चर सापि कला तत्र आसीदेव। एवं
रुद्राध्याये अपि कलानां विषये वयं श्रोतुम् अथवा द्रष्टुं शक्नुमः। एवं बहुषु यदा वयम् अनुसन्धानं कुर्मः बहुत्र कलानां विषये वयं श्रोतुं शक्नुमः। इदानीम् अत्र प्रश्नः चतुष्षष्टिकलाः। तर्हि अत्र एकः प्रश्नः उदेति, किं कलानाम् एतां नाम केवलं चतुष्षष्टि एव कलाः सन्ति वा, न्यूनाधिक्यम् अस्ति वा अत्र? वस्तुतः एषा संख्या निर्दिष्टा नास्ति। कलानां संख्या चतुष्षष्टि इत्येव वक्तुं न शक्नुमः, परन्तु चतुष्षष्टिकला इति यः प्रयोगः अथवा यद् अस्माभिः श्रूयते तत्तु वात्सायनेन लिखित कामसूत्रम् इति ग्रन्थे, तस्मिन् ग्रन्थे 7 भागाः सन्ति। 7 भागेषु प्रथमभागे 3 अध्याये विद्या समुद्देश प्रकरणम् इति किञ्चित् प्रकरणम् उपलभ्यते। यथा कौटिल्यस्य अर्थशास्त्रे अपि वयं पश्यामः एतत् विद्या समुद्देश इतिवत्। अस्मिन्नपि प्रथमभागे 3 अध्याये विद्या समुद्देश इति प्रकरणे तत्र कलानाम् उल्लेखः कृतः, तत्र संख्या पुरस्सरम् उल्लेखः कृतः। 64 कलाः तत्र उक्तमस्ति। कलाः अथवा कौशलानि इत्यपि वयं वक्तुं शक्नुमः। कला इत्युक्ते यथा कला वा भवतु कौशलं वा भवतु जन्मनः वयं प्राप्तुं न शक्नुमः। कला यद् उदाहरणार्थं वयं तत्र वीणावादनं वा भवतु, तबलावादनं वा भवतु, वंशीवादनं वा भवतु, एताः कलाः। एतासां कलानां जन्मतः कोऽपि न प्राप्नोति, अभ्यासेन एव एतद् विशेषरूपेण उत्साहं प्रदर्श्य स्वयं इच्छया यदि कश्चित् अभ्यासं करोति तदा एव कलासु वयं तत्र प्रभुत्वं स्थापयितुं शक्नुमः, दक्षतां प्राप्तुं शक्नुमः। तर्हि अत्र वात्सायनेन अस्मिन् ग्रन्थे 64 कलानाम् एका पट्टी दत्ता, एका सूची तत्र दत्ता वर्तते। तेषां नामानि अस्माभिः ज्ञातव्यानि। कानि तानि अथवा कौशलानि कानि तानि, काः ताः कलाः, तेषाम् एकैकं तत्र नाम अहं कथयामि, तेषां विषये किञ्चिदेव वयं ज्ञातुं प्रयत्नं कुर्मः। तत्र प्रथमं सः कथयति, कलासु आरम्भं करोति गानं प्रथमकला एषा। केवलम् आदौ अहं नामानि वक्तुम् इच्छामि। वयं यतः सर्वेषां प्रत्येकं कलायाः विवरणं दातुं कदाचित् न शक्नुयाम् अल्पे समये, न्यूनातिन्यूनं ताः कलाः काः तेषां नामश्रवणं वयम् आदौ कुर्मः। गीतम् इति एका कला अपि भवितुमर्हति, एतद् विज्ञानमपि भवति। यतः शास्त्रीयं भवति गानं नाम, यत्किमपि यः कश्चित् गायति तद् गानं भवितुं नार्हति। शास्त्रीयं यद् भवति, हिन्दुस्तानी वा भवतु अथवा कर्णाटकसङ्गीतं वा भवतु, यद् गुरुमुखात् अध्ययनं करोति, यद् कौशलं प्राप्नोति, तां कलां यः प्राप्नोति तद् गानकला, एतदेका कला भवति। तद् प्रत्येकं जनेन एतत् सर्वं याः कलाः अत्र उक्ताः सन्ति प्रत्येकं जनेन यदि ज्ञायते अवश्यम् अस्माभिः ज्ञातव्यं। यथा वयं सुभाषितानि वदामः एव, साहित्यसङ्गीतकलाविहीनः साक्षात् पशुपुच्छ विषाणहीनः, तृणन्न खादन्नपि जीवमानः तद्भागदेयं परमं पशूनाम् इति यत् सुभाषिते उच्यते। साहित्यसङ्गीतकलाविहीनः कोऽपि न स्यात्। साहित्यस्य अध्ययनं कुर्यात्, काव्यनाटकादीनाम् एवमेव विविधासु कलासु अपि आसक्तिं प्रदर्शयेत्, उत्साहं प्रदर्शयेत्। न्यूनातिन्यूनम् एकस्यां कलायां सः किञ्चिदेव दक्षतां प्राप्नुयादेव। उदाहरणम् अहं कथयितुम् इच्छामि। इस्रो चेर्मन् आसीत् पूर्वं राधाकृष्णन् महोदयः। उत्तमरूपेण गायनं करोति सः, उत्तमगायकः सः, विज्ञानी अपि अस्ति, गायकोऽपि आसीत्। एवमेव अब्दुल् कलाम् अस्माकं मान्य राष्ट्रपति आसीत्, वीणावादनं सः करोति। एवं कला विज्ञानम् अनयोः मध्ये वस्तुतः कश्चित् कस्यामपि कलायां सिद्धिं प्राप्नोति तर्हि तस्य एकाग्रता वर्धते, एवमेव तस्य पर्सनालिटी डेवलप्मेंट अपि भवति। अवश्यमेव अहं बहून् दृष्टवान्। अत्रैव अस्माकम् असमराज्ये कश्चन विश्वविद्यालयस्य कुलपतिः अस्ति, कॉटन विश्वविद्यालयस्य इति। विश्वमान्य विज्ञानिषु अन्यतमः सः।
केमिस्ट्री मध्ये विश्वमान्यः स तु किमुच्यते तत्र वयलिन् वादने अपि तस्य रुचिः अधिका भवति। अत एव अहं वारं वारं छात्रान् वदामि भवन्तः साहित्येन सह यत्किमपि अध्ययनं कुर्वन्तु एकस्यां कलायां तबला वादनं वा भवतु वीणा वादनं वा भवतु यत्किमपि एका कला अवश्यम् अस्माभिः अधिगन्तव्यं तेन पर्सनालिटी डेवलपमेंट इत्यपि तत्र भवति। अत एव वात्सायनेन या सूची निर्मिता तत्र प्रथमं भवति गानम् इति। गानम् एका कला एव भवति। एकम् उदाहरणम् अहं वक्तुम् इच्छामि। कदाचित् लण्डन् नगरं गतवती आसीत् लता मंगेशकर। तस्याः साक्षात्कारः इंटरव्यू स्वीकरणीयमिति तत्र कश्चन प्रतीक्षमाणः आसीत्। स प्रातः गतवान् 9 वादने तत्र पीए उक्तवान् लता मंगेशकर इदानीं पूजां कुर्वती अस्ति, पूजा अनन्तरं भवता सह तत्र साक्षात्कारः भवति इति। 1 घण्टा अभवत्, घण्टाद्वयम् अभवत्, तथापि सः पत्रकारः पृष्टवान् किम् एतावत्पर्यन्तं सा एतावत् कालपर्यन्तं पूजां करोति वा इति। तदा सः पीए उक्तवान् तस्याः पूजा नाम यत्किञ्चित् सा गुरुमुखेन अधीतवती तस्य एव संगीतकलायाः अभ्यासं कुर्वती अस्ति। प्रतिदिनं सा कुर्वती अस्ति। तदर्थम् 1 घण्टा विशेषरूपेण घण्टाद्वयं सा स्वीकरोति। सा एव तस्याः पूजा भवति। एवं रूपेण गानकला यदस्ति तदर्थम् अस्माभिः परिश्रमः करणीयः। एतदर्थं मन्ये तत्र सूच्यां वात्सायनेन एतस्य गणना कृता वर्तते। यद्यपि 64 कलानां वर्गीकरणं वयं कर्तुं शक्नुमः। उदाहरणं तत्र लिटररी स्किल्स् इति, इंजीनियरिंग स्किल्स् इति इत्यादि रूपेण वयं वर्गीकरणं कर्तुं शक्नुमः अत्र। अथापि समयाभावात् केवलं किञ्चिदिव केषाञ्चन परिचयं वयं कुर्मः। गानम् इति तत्र प्रथमं, द्वितीयं वाद्यं, वाद्यकला अपि अस्माभिः ज्ञातव्यं। प्राचीनकाले 64 कलानाम् अध्ययनम् अध्यापनं भवति स्म इति अस्माभिः बाणभट्टस्य कादम्बर्याम् अपि द्रष्टुं शक्नुमः। दण्डिनः दशकुमारचरिते अपि राज्ञः पुत्राः किं किम् अध्ययनं कृतवन्तः इत्यपि सूची तत्र लभ्यते। एवं वाद्ययन्त्राणां वादनम् अपि अस्माभिः ज्ञातव्यम्। आधुनिककाले तु बहुविधं वयं द्रष्टुं शक्नुमः। प्राचीनकाले परम्परागतरूपेण यानि वाद्ययन्त्राणि आसन् तेषामपि अस्माकं ज्ञानं स्यादेव। नाम अस्माभिः ज्ञातव्यं। नाम अत्र याः कलाः उच्यन्ते 64 कलासु केचन एव 64 कलासु अपि पारङ्गताः आसन् प्राचीनकाले। 64 कलाः भगवता कृष्णेन तत्र सान्दीपनि आश्रमे 64 दिवसेषु एव अधिगताः इत्यपि तत्र उच्यते। एवं भगवता कृष्णेन तत्र एवं बहवः तत्र आसन्। वयम् अस्मिन् काले 64 कलासु न शक्नुमश्चेत् कासुचन कलासु वयं यदि दक्षतां प्राप्नुमः अथवा परिचयं प्राप्नुमः तत् सम्यक् भवति। तर्हि प्रथमं गीतं तथा विविधवाद्ययन्त्राणां चालनं वादनम् इदमपि एकं कौशलम्, एका कला भवति। द्वितीयं भवति। तृतीयं भवति नृत्यं। नृत्यकला अपि प्राचीनकाले तत्र आवश्यकता आसीत्। राजसभासु एतत् सर्वमपि प्रयोगः भवति स्म। अतः नृत्यकला अपि अस्माभिः ज्ञातव्या। इदानीं वयं पश्यामः तत्र प्रतिराज्यं भिन्नं भिन्नं तत्र वयं द्रष्टुं शक्नुमः। भरतनाट्यं वर्तते दक्षिणभारतेषु, तत्र कथक् भवति, एवं कथक्कळि अस्ति, ओडिस्सी नृत्यमस्ति, एवं मणिपुरी नृत्यमस्ति। असमराज्ये बिहू नृत्यमेकं भवति, सत्रिय नृत्यमेकं भवति। एवं विधरूपेण विविधप्रकारक नृत्यं भवति। नाम प्रत्येकं वयं यस्य सारभूतं किमित्युक्ते आधारभूतं सर्वत्रापि मनोविनोदः। गानश्रवणेन, वाद्ययन्त्राणां वादनेन, एवं नृत्यकरणेन प्रत्येकं जनः एक्टिव् भवति, किमपि कार्यं कुर्वाणः तत्र भवति। अतः एतत् सर्वम् उक्तमस्ति। नृत्यमपि एका कला भवति। यस्मिन् अपि कस्मिन् तत्र अस्माभिः प्रयत्नः करणीयः। नो चेत् न्यूनातिन्यूनम् अस्माभिः एतेषाम् आस्वादनं कर्तुं या योग्यता अपेक्षते तदपि अस्माभिः ज्ञातव्यम्। उदाहरणार्थं यदि कश्चन हिन्दुस्तानी गायकः गायनं कुर्वन् अस्ति इति चिन्तयन्तु, वयं
कदाचित् गाने विद्यमान साहित्य विषये अस्माकं लक्ष्यं स्यात्, परन्तु ये संगीतं जानन्ति ते तस्य आलाप विषये तस्य तत्किम् उदात्त अनुदात्त विषये सर्वस्यापि विषये ते श्रद्धया शृण्वन्ति। नाम अप्रिसियेशन् ऑफ म्यूजिक अपि एका कला भवति, न तु सर्वेषु एतद् भवति। अप्रिसियेशन् कथं तस्य गुणगानम् अस्माभिः करणीयं तदपि एकं कार्यम् अस्माकं भवति। एवं नृत्यमपि अस्माभिः ज्ञातव्यं कथं तत्र भवितुमर्हति। एवं आलेख्यम् इति चतुर्थी कला एषा। आलेख्यं नाम ड्राइंग इत्यर्थः अथवा पेंटिंग इत्यर्थः। एतदपि अस्माभिः ज्ञातव्यं भवति। सामान्य रूपेण विशेष रूपेण ये अध्यापन वृत्तौ भवन्ति, टीचिंग प्रोफेशन मध्ये ये भवन्ति, तैः अवश्यमेव तत्र श्यामफलके अथवा हरितफलके अवश्यं कथं चित्रलेखनं करणीयं, सामान्य लघु लघु चित्राणि भाषाध्यापकाः विशेषरूपेण एतद् अवश्यम् अस्माभिः ज्ञातव्यं। यदा वयं शिक्षाशास्त्री पाठनावसरे मया संस्कृतशिक्षणपद्धतिः इति प्रायः वर्षत्रयं वर्षचतुष्टयं पाठितं। तत्र टीचिंग टेक्निक्स इति विषये वयम् एतदपि पाठयामः। प्रत्येकम् अध्यापकः, भावी अध्यापकः चित्रलेखनमपि जानीयात्। मैच स्टिक ड्राइंग इति वयं वदामः। मैच स्टिक ड्राइंग इति मैच स्टिक यदा भवति तदाधारेण कथं ड्राइंग अस्माभिः करणीयम्, एकम् आसन्दस्य अथवा एकस्य उत्पीठिकायाः, एतत् सर्वं वयं पाठयामः। एवम् अत्रापि आलेख्यं, चित्रलेखनं, पेंटिंग विषये अपि प्रत्येकं जनः अवश्यमेव सामान्य ज्ञानं प्राप्नुयात्। विशेषरूपेण एताः काश्चन कलाः बाल्यावस्थात् आरभ्य एव यदि अस्माभिः छात्रेषु रुचिः उत्पद्यते बहु सम्यक् रूपेण ते अभ्यासं कर्तुं शक्नुवन्ति। आलेख्यं प्रत्येकं लघु लघु बालकस्य हस्ते भवन्तः एकं श्वेतकर्गजम् एकं लेखनी अङ्कनीं यच्छन्तु, किमपि किमपि लिखति अथवा चित्रनिर्माणं करोति, सूर्यस्य, पर्वतस्य, नद्यः, एवम् अवश्यं तत्र कुर्वन्ति बालाः। एतदपि आलेख्यम् एका कला भवति। रविवर्मा इति प्रसिद्धः आसीत्, भवन्तः सर्वे जानन्ति। रविवर्मा इति बहवः तादृशाः किमुच्यते आलेख्यकाराः अस्माकं देशे वयं द्रष्टुं शक्नुमः। सापि एका कला भवति। दक्षतां प्राप्तुम् अभ्यासः तत्र करणीयः भवति। यथा कृष्णेन तत्र उक्तं भगवद्गीतायाम् अभ्यासेनैव तु कौन्तेय इति। अत्रापि अभ्यासेन सिद्धिः अत्र भवितुमर्हति। अन्या एका कला अत्र भवति, किञ्चिदिव उच्यते विशेषकछेद्यम् इति एका कला। एषा कला पूर्वकला का आसीत् आलेख्यमिति। आलेख्यम् इत्युक्ते फलकेषु अथवा कुत्रचित् तस्य चित्रलेखनम्। एतद् विशेषकछेद्यकला इत्युक्ते अस्माकं अत्र फाले अथवा देहे इत्यादिषु चित्रकलायाः निर्माणम्। आधुनिकशब्दः प्रयोगः यदि अस्माभिः क्रियते टैटू निर्माणम् इति वदामः, तदेव अस्य नामान्तरं भवति विशेषकछेद्यमिति। नाम अस्माकं देहे सर्वत्रापि कुत्रचित् वयं यदि चित्रनिर्माणं कर्तुम् इच्छामः तद्भवति एषा कला विशेषकछेद्यकला। टैटू इति यदि स्मरन्ति तद् अस्माभिः ज्ञातुं शक्यते। एवम् अन्या एका कला भवति तण्डुलकुसुम विकारः इति। तण्डुलकुसुम विकारः नाम तण्डुलैः कुसुमैः च विशिष्टरूपेण तेषां निर्माणं कृत्वा अस्माभिः डेकोरेशन् क्रियते, सापि एका कला भवति। विशेषरूपेण केरळराज्ये यदा ओणम् इति पर्वदिनं भवति पुष्पैः बहुविध अलङ्कारं ते कुर्वन्ति तत्र विशेषरूपेण। एवं देशस्य विभिन्नभागेषु पर्वदिनेषु तण्डुलैः पुष्पैः यद् अस्माभिः निर्माणं क्रियते, यथा रङ्गवल्ली इति वयं वदामः, एतत् सर्वं कला भवति। रङ्गवल्ली सर्वैः कर्तुं न शक्यते। तद् यद् किमुच्यते तत्र पिष्टमिति वदामः, रङ्गोली पिष्टेन यद् निर्माणं क्रियते रङ्गवल्ली, तत्तु विशेषरूपेण कला एका भवति। तद्वदेव तण्डुलैः एवं कुसुमैः अस्माभिः निर्माणं क्रियते, विशेष डेकोरेशन् क्रियते, सापि एका कला अत्र उक्तं। तस्य नाम भवति विशेषकछेद्यमिति अथवा तदेकं। द्वितीयं तण्डुलकुसुम विकारः इति, एषा एका कला। पुष्पास्तारणम् इति एका कला। पुष्पास्तरणम् इत्युक्ते
विशेषसन्दर्भेषु अस्माकं शय्याया भवति, शय्यायाम् अपि अस्माभिः पुष्पैः यदि किञ्चित् डेकोरेशन् क्रियते तस्य नाम पुष्पास्तरणम्। एतद् भवन्तः सर्वेपि प्रायः जानन्ति। विवाहसन्दर्भे एतस्य उपयोगः अथवा एतस्य प्रयोगः तत्र बेड् डेकोरेशन् इति वदामः वयं। बेड् डेकोरेशन् वित् फ्लवर्स्, तदपि एका कला भवति। एवमेव इतस्ततः कानिचन पुष्पाणि वयं क्षिपामः इति नास्ति तत्र, तस्यापि विशेषरूपेण यदि डेकोरेट् क्रियते तस्याः कलायाः विशिष्टं नाम भवति पुष्पास्तरणम्। पश्यन्तु, मन्ये प्राचीनकाले एतत् सर्वं यदा वयं पठामः प्रत्येकस्मिन्नपि स्पेशलैजेशन् आसीत् इति भाति, नाम प्रोफेशनलिस्ट् जनाः आसन् इति। इदानीं विवाहादिसन्दर्भे वयं मेकअप निमित्तं वधू या भवति तस्याः मेकअप निमित्तं सेपरेट् वयम् आनयामः, ब्यूटिशियन् जनाः आगच्छन्ति। इदानीं सर्वत्रापि वयं स्पेशलैजेशन् पश्यामः, प्राचीनकाले अपि आसीत्। एवं प्रथमरात्रिनिमित्तं यद् या शय्यायाः व्यवस्था करणीया भवति तत्र पुष्पास्तरणम् एतदपि कश्चित् विशेषज्ञः एव आगत्य करोति स्म वा इति भाति। अनेन नाम एतत् कलारूपेण स्वीकृतम्, अतः पुष्पास्तरणमिति। ततः परं भवति अन्या एका कला भवति दशन वसन अंगविरागः इति अथवा अंगरागः इति। दशन वसन अंगरागः इत्युक्ते इदानीं लिप्स् भवति, लिप्स्टिक् वयं वदामः, तद्विषयेपि दशनस्य अंगरागः, वसनस्यापि अंगरागः। विशेषरूपेण दक्षिणभारते उडुपी मध्ये तत्र पर्याय उत्सवः इति भवति, कश्चन उत्सवः। नाम कृष्णमन्दिरस्य पूजा कार्यं प्रत्येकं मठेन वर्षद्वये एकवारं क्रियते। तस्मिन् सन्दर्भे कश्चन उत्सवः भवति, नाम पदग्रहणार्थं प्रायः इदानीं तत्र संक्रान्तिसमये तद् भवति, वर्षद्वये एकवारं भवति। गतवर्षे आसीत् 2026 मध्ये तत् पुनः भवति। तस्मिन् समये ये जनाः तत्र प्रोसेशन् मध्ये गच्छन्ति स्वीय देहस्य उपरि गजस्य अथवा किमुच्यते अस्माभिः टाइगर एतेषां सर्वे व्याघ्रस्य चित्राणां निर्माणं कुर्वन्ति देहस्य उपरि। तदेव उच्यते दशन वसन अंगरागः। अंगरागः नाम कलर्, तत्र लेपः तत्र कुर्वन्ति। एषापि एका कला भवति। एवमेव अग्रे वयं पश्यामः मणिभूमिका कर्म इति एका कला भवति। मणिभूमिका कला नाम तत्र भवन निर्माणं यदा अस्माभिः क्रियते भित्तौ अस्माभिः मणीनामपि मरकतमणीनामपि लेपनं तत्र कुर्वन्ति स्म। श्रूयते ताज्महल् यदा निर्माणं कृतमासीत् तत्रापि भित्तौ मणीनां लेपनं कृतमासीत्, येन तस्य भवनस्य शीतलता अपि भवति, सौन्दर्यमपि वर्धते। परन्तु कालान्तरे बहुभिः तस्येषां मणीनां चौर्यमपि कृतमिति अस्माभिः श्रूयते। तथा तस्य नाम मणि भूमिका कर्म इति एका कला भवति। अनन्तरं तत्र उच्यते शयनरचनम् एषा एका कला। इदानीं पूर्वं पुष्पास्तारणम् इति उक्तं तद् भिन्नम्। अत्र शयनरचनम् इत्युक्ते भवन्तः प्रायः येषाम् अनुभवः अस्ति, 5 स्टार् होटेल् इत्यादिषु गच्छन्ति भवन्तः, यद् बेड् डेकोरेशन् भवति तदेव उच्यते शयनरचनम् इति। एषापि एका कला भवति। तदर्थं विशेषरूपेण ये तत्र कर्मचारिणः भवन्ति तेषां कृते ट्रेनिंग् अपि दीयते, हाउ टू प्रिपेयर द बेड। तत्र आङ्ग्लभाषायाम् उच्यते मेकिंग बेड्स एंड स्प्रेडिंग आउट द कार्पेट इत्यादिकं। नाम एषा अपि एका कला। यद्यपि एतत् सर्वं यदा वयं शृणुमः किम् एताः कलाः वा इति कदाचित् अस्माकं मनसि आयाति। एतत्तु अतीव सरलं खलु इति वयं चिन्तयामः, परन्तु तथा सरलं न भवति। प्राचीनकाले एतेषां विशेष अवधानं, नाम प्रत्येकम् अंशं ते सूक्ष्मरूपेण स्वीकुर्वन्ति स्म। तत्र सिद्धिं यथा प्राप्तव्यं तद् उत्कृष्टं यथा स्यात्, सा यथा कलारूपेण परिणतम् भवति तथा ते प्रयत्नं कुर्वन्ति स्म। एव्रिवेर् परफेक्टनेस् ते प्राप्तुं प्रयत्नं कुर्वन्ति स्म। अतएव शयनरचना अपि प्राचीनकाले राजगृहेषु राज्ञः अथवा राज्ञः यत् परिवारजनाः भवन्ति तेषां सर्वेषामपि यद्
शयन रचना करणीया तत्रापि एकं कौशलं भवति इति तेषां नियुक्तिः प्रायः भवति स्म इति भाति। प्रतिदिनम् एतत् कार्यं तेषां भवति। तेषाम् उत्थानानन्तरं शयनस्य पुनः रचना, शयनात् पूर्वं पुनः एवं रूपेण एषापि एका कला तत्र उक्ता वर्तते। उदकवाद्यम् एषापि एका कला। उदकवाद्यं सरलरूपेण वयं सर्वे जानीमः। जलतरङ्गं भिन्न पात्रेषु जलं सम्पूर्य विशिष्य एकं तत्र शलाकया तेषां तत्र वादनमपि क्रियते। एषापि एका कला भवति उदकवाद्यं, जलतरङ्ग इति वयं ज्ञातुं शक्नुमः। एवमेव उदकघटम् इति एषापि एका कला। एतस्य आङ्ग्ल अनुवादं यदि वयं कुर्मः म्यूजिकल फाउंटेन इत्यर्थः। एतद् एषापि एका कला भवति। भवन्तः यदि कुत्रचित् दृष्टवन्तः स्युः, मैसूरु वृन्दावन गार्डन मध्ये सायंकाले प्रतिदिनम् एतद् भवति म्यूजिकल फाउंटेन। नाम संगीतेन सह तस्य संयोजनं कुर्वन्ति। जलम् उपरि अधः यदा भवति तद् अनुकूलं वा अथवा संगीतानुकूलं जलस्य उपरि गमनम् अधः आगमनम् इत्यादि व्यवस्था तत्र क्रियते। एषापि एका तत्र किमुच्यते कला भवति। प्राचीनकाले एताः कलाः सर्वाः अपि राजगृहेषु, नाम राजानः ये आसन् तेषां जीवनवैभोगः, तत्र प्रत्येकस्मिन् विषये एकैकस्य जनस्य नियुक्तिः तत्र भवति स्म इति भाति। एतदपि उदकघटं। बहुत्र एतस्य मिस्अण्डर्स्टाण्डिङ्ग् कृतमस्ति। उदकघटमित्यत्र जलक्रीडा इति तैः चिन्तितं। नाम जलेन जलक्रीडा यद्भवति, जलेन अन्यस्य उपरि जलस्य स्थापनम् इत्यादि, तस्मिन् अर्थे अत्र प्रयोगः नास्ति। व्याख्यानानि सन्ति। कामसूत्रस्य यशोधरा महोदयेन तत्र जयमङ्गला व्याख्यानं लिखितं। तत्र व्याख्याने अस्माभिः द्रष्टुं शक्यते कस्याः कलायाः वस्तुतः अर्थः कः इति। एवमेव अग्रे वयं गच्छामः। तत्र माल्यग्रथन विकल्पः। वयं मालानां रचनां दृष्टवन्तः स्युः। विविधरूपेण मालानां रचना क्रियते। भगवतः उपरि स्थापनार्थं विशेषरूपेण मालानां रचना क्रियते। यत्र क्वापि भवन्तः भगवतः वेङ्कटेश्वरस्य यदि दर्शनं कर्तुं गच्छन्ति, प्रतिदिनं विशिष्टरूपेण मालानां निर्माणं तत्र क्रियते। न केवलं तत्र प्रत्येकं देवमन्दिरे भगवतः निमित्तं यद् माला निर्माणं क्रियते, प्रतिदिनम् एकविधरूपेण न भवति, विशिष्टरूपेण तत्र मालानां निर्माणं क्रियते। सापि एका कला भवति। वयं सर्वेपि न शक्नुमः, परन्तु यः कुलपरम्परागतरूपेण ये अभ्यासं कृतवन्तः ते एतत् सर्वं जानन्ति। कथं कस्य वर्णस्य पुष्पस्य संयोजनं कुत्र, कथं तस्य व्यवस्था करणीया। माला दीर्घा चेत् तत्र कथं योजनीयं, यदि लघ्वी माला चेत् तत्र पुष्पाणां संयोजनं कथं करणीयं, तत्र सूक्ष्मेक्षिकतया दृष्ट्वा सापि एका कला इति उक्तमस्ति। माल्य ग्रन्थन विकारः इत्युक्ते सेपरेट् नाम विविध प्रकारक माल्यानां ग्रथनं कथं करणीयम्। एवमेव तत्र शेखरपीडयोजनं नामानि विचित्राणि सन्ति। शेखरपीडयोजनम् इत्युक्ते टर्बन् इत्यर्थः। यथा वयं टर्बन् निर्माणं कुर्मः, इदानीं सिख् जनाः कुर्वन्ति, तद् विशिष्टं भवति, एकविधरूपेण भवति। भवन्तः राजस्थानेषु गच्छन्तु अथवा अन्यान्य प्रदेशेषु गच्छन्तु, प्रत्येकं टर्बन् विशिष्टरूपेण निर्मितं भवति। अहम् इदानीमेव तत्र गुजरात् राज्येषु यदा गतवान्, तत्र एकं म्यूजियम् आसीत्, अहमदाबाद् मध्ये एकं म्यूजियम्। तत्र विविध प्रकारक टर्बन् यद्भवति नाम शिरस्त्राणं, तस्य निर्माणं तत्सर्वमपि तत्र स्थापितम् आसीत्। नाम एतदपि एकं कौशलं भवति। यतः प्राचीनकाले अथवा तेषु दिनेषु इदानीमपि बहवः विवाहादिसन्दर्भेषु उपयोगं कुर्वन्ति। ग्रामीणप्रदेशेषु प्रतिदिनं तस्य प्रयोगं कुर्वन्ति। एतत् समाजे एकं गौरवस्थानं सूचयति स्म। तथा तद् किमुच्यते, शिखरपीडा बन्धनं योजनमपि एका कला आसीत्। तत् विशिष्टरूपेण भवन्तः यूट्यूब् मध्ये अपि द्रष्टुं शक्नुवन्ति। कतिविधरूपेण तद् भवितुमर्हति। सर्वत्रापि मानवस्य वयं वदामः सर्वदा क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे। नाम तस्य क्रिएटिविटी,
तस्य बुद्धिमत्ता तदाधारेण मानवः बहुविधं कर्तुं शक्नोति। अद्य यत् पाकः अस्माभिः निर्माणं कृतं तद् द्वितीयदिने वयं भोक्तुं न इच्छामः, अथवा प्रातः यत् निर्मितं तत् सायङ्काले भोक्तुं वयं न इच्छामः, नूतनं वयम् इच्छामः। एवं प्रत्येकस्मिन् कर्मणि नाम यत् बन्धनं केवलं किमर्थं शैत्यस्य अवरोधार्थं वा सामान्यरूपेण वयं बन्धनं कुर्मः इति न, तत्रापि एका कलात्वेन स्वीकृत्य तस्यापि बन्धनं विशेषरूपेण ते कुर्वन्ति स्म। एषापि एका कला। एवं कर्णपत्रभङ्गः नाम कर्णयोः मध्ये यद् आभरणानि वयं धरामः, पश्यन्तु कण्ठाभरणम् इत्यादिकं धारणे क्लेशः न भवति, तत् अतीव सरलरूपेण एवं बन्धनं कुर्मः, परन्तु कर्णाभरणयोः विशेषरूपेण अस्माभिः अवधानं दातव्यं भवति। यदि सर्वेषां प्राचीनकाले पुरुषाः महिलाः अपि तत्र आभरणानि धरन्ति स्म। मोहेञ्जोदारो इत्यादिषु वयं यदि चित्राणि हरप्पा इत्यादिषु वयं शिलालेखान् पश्यामः, पुरुषाः अपि ते तत्र किमुच्यते सर्वमपि ते धरन्ति स्म प्राचीनकाले। कालान्तरे तत्र त्यागः कृतः, परन्तु सर्वमपि तत्र नाम वेशभूषणेषु ते अपि कुर्वन्ति स्म। कर्णपत्रभङ्गः नाम हौ टु मेक् इयर् रिङ्ग्स्, तेषां निर्माणं पुनः धारणं तेषां विशेष अवधानं दातव्यम् इति तत्र उक्तमस्ति कर्णपत्रभङ्गः। एवमेव गन्धयुक्तिः इत्युक्ते अत्र विशेषरूपेण पर्फ्यूम् निर्माणं, सुगन्ध सुवासनायुक्त किमुच्यते तत्र पर्फ्यूम्स् यद् भवति इदानीं वयं पश्यामः, तेषां निर्माणमपि एका कला आसीत् प्राचीनकाले। तदपि वयम् आधुनिककाले इदानीं तु बृहत् इण्डस्ट्री एव भवति, पर्फ्यूम् इण्डस्ट्रीस् वयं पश्यामः, प्राचीनकाले तदपि कलात्वेन अस्माभिः स्वीकृतमासीत्। एवमेव भूषणयोजनम्, आभरणानां योजनम्, आभरणानि कुत्र योजनं करणीयम् अस्माभिः, कथं योजयामश्चेत् तत् सुन्दररूपेण द्रष्टुं शक्यते अस्माभिः इति विशेषरूपेण तेषां तत्र वलयः भवति स्म, कङ्कणं भवति स्म, माला तत्र भवति स्म, एतत् सर्वमपि कुत्र कथं धारणीयं तदपि तत्र उच्यते स्म। इदानीं यथा वयं ड्रेस् कोड् इति वदामः, नाम काण्ट्रास्ट् ड्रेस् वयं एतद् धरामः वयं। यदि वैट् शर्ट् भवति अधः ब्लाक् पैंट भवति, ब्लाक् पैंट यदि तत्र वैट् पैंट यदि भवति तर्हि उपरि वर्णयुक्तम् एतद् शर्ट् वयं धरामः। एवं प्रकारेण तत्र भूषणयोजनम् अपि एका कला आसीत्। एतदपि अस्माभिः चिन्तयन् देशकालपरिस्थिति अनुगुणम् अस्माभिः भूषणस्य धारणं करणीयम्। यदि वयं मन्दिरं गच्छामः तदनुकूलभूषणम् एव अस्माभिः धरणीयम्। यदि शीतकालः अस्ति तर्हि तदनुकूल वस्त्रधारणं यथा कुर्मः तद्वत् भूषणयोजनम् अपि एका कला भवति। अत एव वयं यदा कदापि कमपि जनं मिलामः, वस्त्रेण वपुषा वाचा विद्यया विनयेन चेति यद् उच्यते, वस्त्रेण वपुषा वाचा, वस्त्रेण अपि तस्य पर्सनालिटी तस्य व्यक्तित्वं वयं ज्ञातुं शक्नुमः। अतः वस्त्रधारणम् अपि अतीव वैशेषं तत्र आवहति। केचन अत्र विशेष अवधानमपि यच्छन्ति वस्त्रक्रयणे अपि, केचन तु यथा कथमपि भवतु इत्यपि चलन्ति, परन्तु एतदपि एकम् अस्माभिः विशेषरूपेण कस्यचन जनस्य सविधे गन्तव्यं, राज्यपालन मेलनीयः, मुख्यमन्त्री महोदय मेलनीयः, तादृशसन्दर्भे तदनुकूलवेशभूषादिकं यदि धरामः तर्हि अस्माकं व्यक्तित्वस्यापि तत्र भवति। एवमेव बहुविधम् उक्तमस्ति। ऐन्द्रजालं, लघु लघु ऐन्द्रजालस्यापि ज्ञानं स्यादिति, अत्र एक्स्पर्ट् वयं भवितुं न शक्नुमः, ऐन्द्रजालम् अपि एका कला तत्र भवति। एवं तत्र विचित्र शाकभक्षनिर्माणकला, एतदपि सर्वैः अवगन्तव्यं। विचित्र नाम विविधप्रकारक इत्यर्थः, विविधप्रकारकशाकभक्षादीनां निर्माणम् एतद् अवश्यम् अस्माभिः ज्ञातव्यं प्रत्येकं जनेन। एतत् केवलं महिलानां कार्यमिति न चिन्तनीयं, प्रत्येकं पुरुषः अपि। भीमः अत्र तत्र आसीत्, नलः आसीत्, नलपाकः इति उच्यते, भीमपाकः इति उच्यते। एवं पाकनिर्माणे अपि पश्यन्तु, पाकनिर्माणे विषयद्वयम्, एकं तु शुचिः अनन्तरं रुचिः।
एतद् उभयमपि अस्माभिः ज्ञातव्यं भवति। सामान्य वयं पुरुषाः प्रायः वयं ब्रह्मचारिणः ये भवन्ति समयाभावात् ते किं कुर्वन्ति, अन्नं पप्पु इति नाम केवलं तत् किमुच्यते अस्माभिः दाल् चावल् अनेनैव ते चालयन्ति। परन्तु यदा समयः मिलति नूतन शाकानां भक्षाणां निर्माणे अस्माभिः प्रयत्नः करणीयः। यदि भवन्तः एतत् ज्ञातुम् इच्छन्ति अल्पैः पदार्थैः बहुविध भक्षाणां शाकानां निर्माणं कथम् इति ज्ञातुम् अवश्यमेव भवन्तः जगन्नाथपुरी अपि गच्छन्तु। तत्र आनंद बजार मध्ये भगवतः जगन्नाथस्य दर्शनं कृतम्, आनंद बजार मध्ये भोजनमपि मया कृतं, तत्र द्रष्टुं शक्यते। एवं उडुपी मध्ये तत्र चौकी भोजनम् इति भवति, एकं विशेषरूपेण भोजनं। तत्र पदार्थानां गणना भवन्तः कर्तुं न शक्नुवन्ति। नाम पञ्चविध किमुच्यते तत्र मधुरपदार्थाः विशेषरूपेण तत्र भोजनं भवति। एवं शाकादीनाम् एवं भक्षाणां निर्माणे अपि अस्माकं सौविध्यं स्यात् अथवा ज्ञानं स्यात्। इदानीं तु बहुत्र यूट्यूब् इत्यादिषु वयं द्रष्टुं शक्नुमः अल्पे समये कथं नूतन ब्रेक्फास्ट् निर्माणं कर्तुं शक्यते। यदि अन्नं रात्रौ किञ्चित् अवशिष्टं तस्य प्रातः काले पुनः तस्य विशेषरूपेण एवं रूपेण भक्ष्यभोज्यादीनां निर्माणे अपि अस्माकम् एका कला तत्र भवेदेव। पानकरस निर्माणमपि एका कला। मॉकटेल इति वयं वदामः। बहुत्र भोजनान्ते तत्र होटेल्स् मध्ये इत्यादिषु वयं तद् स्वीकुर्मः। नाम शर्बत् इति वयं वदामः, सोडा इति वा भवति, यत्किमपि भवतु, निम्बू शर्बत् इति उच्यते अस्माभिः। तद् प्रायः कोकोकोला इत्यादि अपेक्षा एतद् सहजतया हर्बल द्वारा अस्माभिः निर्माणं करणीयम्। अत्र तादृशपदार्थानां अपेक्षया गृहे वयं निर्मातुं यत् शक्नुमः तेषां निर्माणं कर्तुमपि एकं कौशलम् अपेक्षते। विशेषरूपेण समर् मध्ये ग्रीष्मकाले अस्माभिः भवन्तः यत्किमपि पिबन्तु, एकवारं निम्बू शर्बत् पिबन्ति चेत् तेन यः आनन्दः शक्तिं च वयं प्राप्नुमः तद् अगणनीयं भवति, वक्तुमपि वयं न शक्नुमः। एवं रूपेण तत्र भवति। किञ्चित् वेगेन अहम् एतावत्पर्यन्तं 64 कलासु मया 24 नामानि एव उक्तानि, इतोपि 40 सन्ति। तेषां एतत् बहुविधरूपेण बुद्धेश्वर महोदयेन अन्यैः सम्यक् उक्तं, गवेषणं करणीयमस्ति। एतत् सर्वं वर्गीकरणं कृत्वा एतत् ह्यूमन् पर्सनालिटी डेवलप्मेंट निमित्त सम्बद्ध कलाः। एवं प्रत्येकं लिटररी कलाः कति सन्ति। अग्रे उच्यते अस्माभिः समस्यापूर्ति एका कला, अन्त्याक्षरी एका कला, एवं दत्तपदी यद् अवधाने अष्टावधाने वयं प्रयोगं कुर्मः तद् एकैकोऽपि तत्र पृच्छकः यद्यत् पृच्छति तद् एका कला एव आसीत् तत्र प्राचीनकाले। एवमेव सूत्रक्रीडा इत्यपि उच्यते। वीणा डमरुक वाद्य कौशलं वेगेन पठामि। वीणा डमरुक, यद्यपि वाद्यकला इति पूर्वम् उक्तं तथापि वीणायाः डमरुकस्य च विशेषरूपेण अत्र कलात्वेन स्वीकृतं। यतः वीणा तत्र तन्त्री द्वारा वादनं भवति, पटुः तत्र भवेत्। प्रवीणः इति शब्दः एकः प्रयोज्यते अस्माभिः। नाम वीणावादने यः प्रकृष्टः उत्तमः आसीत् तस्य प्रवीण इति शब्दः प्रयोगः प्राचीनकाले भवति स्म। अत एव वीणावादस्य पृथक् कलात्वेन वाद्ययन्त्रात् भिन्नरूपेण स्वीकृतमस्ति। प्रहेलिका अपि एका कला भवति। कथं प्रहेलिकाः वक्तव्याः, यथा तत्र अस्माभिः उच्यते कं बलवन्तं शीतं न बाधते। अत्र एकः प्रश्नः क्रियते, कं बलवन्तं शीतं न बाधते। एषा प्रहेलिका। प्रश्नः कृतः, कः सः बलवान् यस्मै शीतं न बाधते। अत्र प्रश्ने एव उत्तरमस्ति। कं बलवन्तमिति पदयोः योजनं यदि वयं कुर्मः तर्हि कंबलवन्तं शीतं न बाधते। कंबलवन्तं यः शीतं न बाधते। एवं रूपेण वक्तुं विशेषरूपेण यदा बालाः भवन्ति, वयं कश्चन पारिवारिककार्यक्रमे भागग्रहणं कुर्मः, बालाः भवन्ति, कोलाहलं कुर्वन्तः भवन्ति, तान् आहूय उपविश्य एतादृशप्रहेलिकाः अस्माभिः प्रष्टव्याः। कक्षासु अपि वयं प्रष्टुं शक्नुमः। निरन्तररूपेण पाठनेन सह मध्ये मध्ये एतादृशप्रहेलिका कथनमपि वयं यदि जानीमः प्रष्टुं शक्नुमः, सापि एका कला भवति। एवं कं बलवन्तं
तत्र भोजनान्ते किं पथ्यं जयन्तः कस्य वै सुतः तक्रं शक्रस्य दुर्लभम् इति अन्ते उत्तरं भवति। एवं रूपेण अस्माभिः एतत् सर्वमपि ज्ञातव्यं भवति। प्रहेलिका कथनं प्रतिमाला इति एका कला, तद् अन्त्याक्षरी इत्यस्य पर्यायपदं भवति। प्रतिमाला इति एका कला। एवमेव पुस्तकवाचनं पश्यन्तु, इदमपि एकं कला इत्येव स्वीकृतं। बुक् रीडिङ्ग् किमर्थम् एतत् स्वीकृतम् इत्युक्ते बुक् रीडिङ्ग् समये अस्माभिः केवलं कण्टिन्यूस्लि धाराप्रवाहरूपेण पठनं न भवति। कुत्र यति विरामः यथा श्लोकेषु भवति तद्वदेव अत्रापि अस्माभिः कुत्र विरामः, अल्पविरामः कुत्र, पूर्णविरामः कुत्र, उद्गारवाचकचिह्नं कुत्र अस्ति, प्रश्नवाचकचिह्नं कुत्र अस्ति, एतत् सर्वं मनसि निधाय अस्माभिः पठनं करणीयं। शिक्षाशास्त्री कक्षासु वयं पठनकौशलं वाचनकौशलम् इति विशेषरूपेण अध्यापकानां कृते पाठयामः। एतदपि एकं कौशलमस्ति तत्र। नाटक आख्यायिका दर्शनं नाम रंगमञ्चे नटनम्, आख्यायिका कथा वाचनम्, एतदपि एका कला भवति। इदानीं बहुत्र कथावाचकाः वयं द्रष्टुं शक्नुमः, भागवतकथावाचकाः। एवं नटनमपि एका कला भवति। तदपि अस्माभिः सामान्यरूपेण अभ्यासः अस्माभिः करणीयः भवति। एवं तत्र उच्यते तक्षणम् इति एकं तद्भवति कार्पेण्टरी, नाम कार्पेण्टरी अपि एका कला तत्र प्राचीनकाले। नाम कथं काष्ठैः अस्माभिः यत्किमपि निर्माणं क्रियते सापि एका कला इति तत्र स्वीकृतमस्ति। अत एव कार्पेण्टरी, वास्तुविद्या, आर्किटेक्चर्, वास्तुकलायाः ज्ञानं, कस्यां दिशि किं तत्र स्यात्, नूतन गृहनिर्माणं वयं कुर्मः, भगवतः प्रकोष्ठः कुत्र स्यात्, ईशान्ये ईशः वसति, आग्नेये पाकगृहं, नैऋत्ये यजमानः, एवं रूपेण कः प्रकोष्ठः कुत्र भवेत् इति सामान्यज्ञानं, वास्तुज्ञानम् अस्माकं स्यात्। आर्किटेक्चर् इति वयं वक्तुं शक्नुमः। एवं रूपेण धातुवादः इति कथं भूमौ विद्यमान मिनरल्स् अस्माभिः स्वीकरणीयं, तद्विषये अपि धातुविद्या इति काचित् विद्या भवति। एवमेव तत्र वृक्ष आयुर्वेदज्ञानं, वृक्षायुर्वेदज्ञानं, सामान्यज्ञानं, प्रत्येकं जनस्य आयुः वर्धनं, अस्माकं शरीरस्य मानसिक शारीरिक स्वास्थ्य संरक्षणार्थं यत्किमपि आवश्यकं ये उपायः आयुर्वेदशास्त्रे उक्तमस्ति तस्यापि ज्ञानं स्यात्। एवं वृक्षो रक्षति रक्षितः इति उक्तं, तस्मात् वृक्षाणामपि रक्षणं कथं, तेषाम् आरोपणम् इत्यादिकमपि अवश्यं प्रत्येकं जनेन ज्ञातव्यम्। एवमेव तत्र मेषकुक्कुट युद्धविविधः, एतदपि संक्रांति दिवसेषु एव अयं कार्यक्रमः अस्माभिः आयोजितः। बहुत्र मेषादीनां युद्धमपि कारयन्ति। मेष कुक्कुट इत्यादीनां युद्धं कथं कारणीयम्, एषापि एका कला भवति इति। नाम एतद् कुक्कुटानां युद्धम् इदानीं यद् श्रूयते ग्रामीणप्रदेशेषु नवीनं न, एतत् प्राचीनकाले एव आसीत्, सापि कला। पश्यन्तु, वात्सायनेन कामसूत्रं लिखितं 2000 to 600 AD मध्ये लिखितं, 200 to 600 AD मध्ये तस्य कालः। अद्य आरभ्य वयं 2000 वर्ष पूर्वमपि एतद् आसीत्, अतः नूतनम् इति वक्तुं न शक्यते। यदि तत्र कोर्ट् द्वारा बैन् क्रियते अस्माभिः एतत् प्रमाणं दर्शयितुं शक्यते। पश्यन्तु, एतत् नूतनं नास्ति, एतत् प्राचीनकालादासीत्, अस्माकं देशे आसीदेव इति वक्तुं शक्नुमः। एवमेव तत्र अक्षरमुष्टिका कथनं, नाम वर्ड बिल्डिंग कॉम्पिटिशन, वर्ड बिल्डिंग अपि एकं पदम् उच्यते, पदस्य अन्तिमवर्णं स्वीकृत्य नूतन पदस्य निर्माणम्, एतादपि एका क्रीडा तत्र भवति। देशभाषा विज्ञानं, देशभाषा विज्ञानं नाम विविध प्रदेशेषु प्रयुज्यमान विविध भाषाणां ज्ञानं। यदि कश्चित् असमराज्ये आगच्छति अत्रत्य भाषा ज्ञानं स्यात्, यदि आन्ध्रप्रदेशे गच्छति तत्र तेलुगु भाषायाः ज्ञानं प्राप्नुयात्। इदानीम् एतत् सौभाग्यं केन्द्रीय संस्कृत विश्वविद्यालयस्य ये अध्यापकाः सन्ति, विविध परिसरेषु तेषां तदा तदा स्थानान्तरणं भवति। अनेन कारणेन मया दृष्टं बहवः बहुभाषा कोविदाः सन्ति। अस्माकं प्रातस्मरणीयाः गुरवः आसन् रामानुजदेवनाथन् महोदयः, तेषां मातृभाषा तमिळ्, कार्यं कृतं तत्र ओडिस्सा पुर्यां कार्यं कृतं,
ओरिया भाषायाम् एवं धारा प्रवाहरूपेण ते वदन्ति स्म, एवम् आङ्ग्लभाषया वदन्ति स्म, हिंदी भाषया वदन्ति स्म, संस्कृतभाषाविषये तु वक्तव्यं नास्ति। विविधभाषाणां ज्ञानं तेषाम् आसीत्। नाम यस्य यस्य राज्यस्य भाषाज्ञानम् अस्माकं भवति तस्मिन् राज्ये वयं निस्सङ्कोचं सर्वत्र भ्रमणं कर्तुं शक्नुमः। अस्माकं पूर्व प्रधानमन्त्री आसीत् PV नरसिंहराव महोदय। 14 भाषाः अपेक्षा अधिकभाषाः स जानाति। एवं बहवः तादृशाः सन्ति। तेषां नाम विविधभाषासु भाषणम् अपि एकं कौशलं भवति, तदपि अस्माभिः ज्ञातव्यं। प्रायः एतत्तु गुप्तचराः ये आसन् तत्र प्राचीनकाले तेषां कृते एषा कला तद् अवश्यं पाठयन्ति स्म। एतत् प्रोफेशन् अनुगुणं गुप्तचराः तत्र महिलाः अपि भवन्ति स्म। विविध अन्यराज्येषु गत्वा तत्र उषित्वा तद्वदेव व्यवहारं कृत्वा तत्र राज्ञः समीपे ते गच्छन्ति स्म। तदर्थं भाषाज्ञानं सर्वमपि ट्रेनिङ्ग् दत्त्वा प्रेषयन्ति स्म। यथा इदानीम् आधुनिककाले वयं जर्मन् देशं गत्वा संस्कृतं पाठयितुम् इच्छामश्चेत् वयम् इदानीं किं कुर्मः, 6 months जर्मन् स्पीकिङ्ग् कोर्स् वयम् अवगच्छामः, तदनन्तरं वयं तत्र गच्छामः। एवं रूपेण तत्र भाषाज्ञानम् अपि एका कला भवति। पुष्पशकटिका इत्युक्ते अस्माकं वाहनानि यानि भवन्ति, वाहनानाम् उपरि अपि अस्माभिः पुष्पैः अपि किं तत्र डेकोरेशन् करणीयम्। इदानीं विवाहसन्दर्भेषु वरस्य यद् वाहनं भवति तदर्थं वयम् अन्यत्र प्रेषयामः, किं वयं स्वयं कर्तुं न शक्नुमः। तत् वाहनस्य पुष्पैः यद् डेकोरेशन् करणीयं भवति तद् कश्चन विशिष्टजनः एव तत्र भवति। किमर्थमित्युक्ते एषा एका कला भवति। अतः किं पुष्प उक्तमस्ति, पुष्पशकटिका। शकटिका नाम वाहनस्य निर्माणं, वाहनस्य पुष्पैः अलङ्करणम्। एवमेव तत्र समस्यापूर्तिः अपि एका कला तत्र उक्तमस्ति। नाम यथा वयं सर्वे जानीमः, एकम् अन्तिमं श्लोकस्य अन्तिमपादं दीयते, अनन्तरं पादत्रयं पूरणीयं भवति। क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे इति अन्तिमपादः। तदनु उपरि अस्माभिः किं करणीयं भवति, पादत्रयस्य निर्माणं करणीयं भवति। एषा अपि एका कला भवति। एवमेव अन्ते अभिधानकोशः अपि एका कला, कोशज्ञानम् अपि एका कला इति तत्र प्राचीनकाले उक्तमासीत्। नाम एकाक्षरकोशः, अमरकोशः इत्यादीनां कोशानां ज्ञानेन शब्दज्ञानं वर्धते। शब्दज्ञानेन साहित्यस्य पठनावसरे कोशं विना अपि वयम् अवगन्तुं शक्नुमः। अतएव कोशज्ञानमपि एका कला आसीत्। छन्दोज्ञानं, छन्दसां ज्ञानमपि प्रत्येकं जनेन प्राप्तव्यं। वयं सामान्यरूपेण अनुष्टुप्, इन्द्रवज्र, उपेन्द्रवज्र नाम 8 अक्षराणि, 11 अक्षराणि, 12 अक्षराणि पर्यन्तं जानीमः। तद् ऊर्ध्वमपि अस्माभिः बृहति, गायत्री इत्यादि विशिष्टछन्दसां ज्ञानमपि अस्माकम् अवश्यमेव स्यात्। एवमेव तत्र वस्त्रगोपनानि इति काचित् कला भवति। द्यूतक्रीडा या भवति सापि एका कला भवति। पश्यन्तु, द्यूतक्रीडायां शकुनी तत्र प्रसिद्धः आसीत्। तस्यां कलायां सः निपुणः आसीत्। कथं तस्य प्रयोगः, एकम् आवश्यकं, 2 आवश्यकं, 3 आवश्यकानि, तदर्थं किं करणीयं, यदा अस्माकम् आवश्यकता भवति तदनु सः एक्स्पर्ट् तत्र आसीत्। एवमेव तत्र बालक्रीडनकानि एतदपि एकमासीत्। विशेषरूपेण प्राचीनकाले संयुक्तकुटुम्बाः आसन्, जायिण्ट् फ्यामिलीस् भवन्ति स्म। तस्मिन् समये बहवः बालाः भवन्ति स्म गृहेषु। तेषां निमित्तम् इदानीं तु वयम् आपणानि वयं पश्यामः, टाय्स् आपणानि इदानीं दृश्यन्ते। प्राचीनकाले नासीत्, अस्माभिरेव निर्माणं करणीयम् आसीत्। बालानां कृते तेषां तोषणार्थं, क्रीडनार्थं बालकानां कृते यानि क्रीडनकानि आवश्यकानि तेषामपि निर्माणं तत्र करणीयमासीत्। एवं बहुविधरूपेण तत्र उक्तमस्ति। 64 कलानां विषये, संख्याविषये अस्माभिः एतत् नैर्भर्यं नास्ति। 64 कलाः, एताः कलाः प्राचीनकाले आसन्, इदानीमपि अनुवर्तन्ते, प्रासङ्गिकता अस्ति। वैज्ञान एतेषां प्रत्येकं कलायाः विषये अस्माभिः विशेषरूपेण अनुसन्धानं करणीयं। तत्र का वैज्ञानिकता अस्ति, कस्याः कलायाः उपयोगः
केन स्वीकर्तुं शक्यते एतद् अनुकूलम् अस्माकम् अनुकूलं कलाः काः सन्ति तद् अस्माभिः स्वीकरणीयं यद् न अस्माकं कृते नावश्यकं तद् अस्माकं कृते आवश्यकता नास्ति इदानीम् अस्माभिः चिन्तनीयम् अत्रैव समापनं नास्ति अस्माकम् इतोपि नूतनकलाः अपि अस्माभिः योजयितुं शक्यते अत्र यदा आत्मरक्षणार्थम् इदानीं बालिकानाम् आत्मरक्षणार्थं तेषां कृते सामान्यरूपेण लघु यत्किमपि वयं कराटे इत्यादिकं वदामः स्वयं ते आत्मरक्षणं कथं कर्तुं शक्नुयुः सा कलापि तत्र शिक्षणीया भवति आधुनिकदेशकाल उपयोगी याः नूतनाः कलाः अपेक्षन्ते कंप्यूटर् ज्ञानम् एषापि एका कला भवति सामान्यं न प्रत्येकं जनेन वयं साक्षरता इति वदामः तत्र कंप्यूटर् लिटरेसी अपि एकं योजनीयं भवति एवं प्रत्येकं जनः यद्यत् कौशलम् अपेक्षते तद् अस्माभिः अवश्यम् आत्मसात् करणीयम् उदाहरणम् एकम् उक्त्वा समापयामि इतिहास अध्यापकः यः भवति हिस्ट्री टीचर् यः भवति तस्य कृते यद् अस्माकं भारतदेशस्य मानचित्रं भवति तद् मानचित्रम् अदृष्ट्वा एव सः किं स्थानं यदि मानचित्रं वयं पृष्ठतः स्थापयित्वा सः अत्र गङ्गा भवति अत्र हिमालयः अस्ति इति वक्तुं शक्नुयात् सापि एका कला भवति प्रत्येकं जनस्य तस्य वृत्त्यनुगुणम् अपेक्षिताः नूतनकलाः अपि अस्माभिः योजयितुं शक्यते मया किञ्चिदिव अत्र उक्तमस्ति बहु न उक्तं मया वस्तुतः बहु वक्तव्यम् इति मम इच्छा आसीत् परन्तु समयः अल्पः भवति परन्तु गवेषणीयं बहु अस्ति अत्र अतः मया यत्किञ्चित् आचार्यात् पादमादत्ते एव मया यत्किञ्चित् अधिगतं तत् केवलं 25% इतोपि ज्ञातव्यं बहु अत्र अस्ति वस्तुतः मम एका सूचना अस्ति भवतां सर्वेषां कृते वात्सायनेन लिखितं कामशास्त्रं यत् तृतीयभागे प्रथमभागे तृतीयोऽध्यायः अस्ति विद्यासमुद्देशः इति तत्र यशोधर महोदयेन जयमङ्गल इति व्याख्यानं लिखितं तद् अवश्यं पठनीयं विस्तरेण अस्माभिः अवश्यं तत्र अवधानं करणीयं पुनः शोधगङ्गायां यद् रिजर्वयर् भवति अस्माकं शोधप्रबन्धानां तत्र केनापि अस्मिन् विषये शोधः कृतो वा तदपि अस्माभिः अन्वेषणीयं यदि कृतं चेत् तेन किं कृतं तत्र वाट् इस् द गैप् का न्यूनता तत्र दृश्यते तदनु अस्माभिः अग्रे अनुवर्तनं करणीयं भवति इत्थं वैज्ञानिकदृष्ट्या चतुष्षष्टिकलाः अस्माभिः अवश्यं गवेषणीयं कार्यं बहु अस्ति अस्माभिः सर्वैः सम्भूय प्रत्येकं जनेन वयमत्र इदानीं मया संख्या दृश्यते 32 जनाः वयं स्मः अत्र प्रत्येकं जनः यदि कलाद्वयं स्वीकुर्मः चेत् 64 कलाः भवन्ति तत् स्वीकृत्य प्रत्येकं जनेन अनुसन्धानम् इति क्रियते वयं नूतनं किञ्चित् दातुं शक्नुमः एवं भारतीयज्ञानपरम्परायाम् इदमपि अन्तर्भवति इदानीं सर्वत्र एतस्य उपयोगः भवितुमर्हति अत एव मह्यम् अवसरं दत्तवद्भ्यः व्यासश्री ज्ञानदीप सञ्चालकाय सन्ति विशेषरूपेण हरे कृष्ण शतपति महोदयः मया अद्य स्मरणीयः यतः महोदयस्य इदानीम् अहम् अत्र अस्मि इत्युक्ते तत्र महोदय एव कारणीभूतः समये समये अस्माकं पदोन्नतिः झटिति एव अल्पे एव काले आचार्यपदस्य प्राप्तिः महोदयेन कृतः तस्मात् हेतोः एव वयम् अत्र स्मः अतः महोदय यद्यपि कार्यबाहुल्यात् अस्माकं सर्वदा मार्गदर्शनं करोति एव तस्मै अपि अहं विशेषरूपेण अभिनन्दनं समर्प्य अत्रैव समर्पयामि सर्वेभ्यः धन्यवादः वयं कृतकृत्याः आचार्याः भवन्तः स्वल्पीयसा कालेन 64 कलानां विषये अत्र सम्यक् उपस्थापितवन्तः तत्र कलाः बह्व्यः सन्ति तत्र कलायाः आलोचनं वा कलायाः दर्शनम् आदौ वेदे भवति इति भवन्तः उक्तवन्तः पुनश्च कला इति शब्दस्य यः अर्थ तस्य बहवः अर्थाः भवितुमर्हन्ति तत्र दक्षता तत्र यथा दक्षता भवति एका कला कौशलं कौशलम् इति भवन्तः उक्तवन्तः तत्र कालिकापुराणे वैदिकमन्त्रे तत्र कलायाः आलोचनं दृश्यते विश्वकर्मा भवति माने आर्किटेक्ट यः प्रसिद्धः आर्किटेक्ट वर्तते सोऽपि कलाविद् आसीत् तत्र रुद्राध्याये कलाविषये आलोचनमपि दृश्यते तत्र कलायाः संख्या निर्दिष्टा भवितुं नार्हति
यतोहि तत्र बहुविधाः कलाः सन्ति। तत्र कामसूत्रस्य 7 विभागाः सन्ति इति भवन्तः उक्तवन्तः। तत्र तृतीय अध्याये विद्यासमुद्देशे तत्र 64 कलानां तत्र उल्लेखः वर्तते। तत्र 64 कलानां भवन्तः अत्र उपस्थापितवन्तः, यथा गानं, वाद्यं, नृत्यं, नाट्यम्, आलेख्यं, तत्र विशेषकछेद्यं टेटो इति यद् उच्यते इदानीं, तण्डुल कुसुमवली विकाराः, पुष्पास्तरणं, बेड डेकोरेशन इति, दशन वसनांगरागाः, पुनः मणिभूमिका कर्म, शयन रचनम, पुनश्च उदक वाद्यं, जलतरंग इति इदानीम् उच्यते। पुनश्च उदक घातः, म्यूजिकल तत्र फाउंटेन अपि भवन्त इति उक्तवन्तः। चित्रयोगाः, माल्यग्रथनं, माल्यग्रथन विकल्पाः, तत्र पुनश्च शेखरपीडयोजनं, टर्बाइन, पगड़ी इति यद् उच्यते, तत्र नेपथ्ययोगः, कर्णपत्रभङ्गाः, हाउ टू मेक इयर रिंग इति भवन्तः उक्तवन्तः। पुनश्च गन्धयुक्ति, परफ्यूम विभिन्न प्रकारेण तत्र भवन्ति तस्य। पुनश्च भूषणायोजनं, माने ड्रेस कोड, माने ड्रेस कोड इति उच्यते। कंट्रास्ट माने ड्रेस कोड कथम अस्माभिः परिधेयं, तत्र ऐन्द्रजालं, कौचुमारयोगाः, हस्तलाघवं, पुनश्च चित्रशाक पूक भक्ष्य विकारक्रियाः, पुनश्च पानक रसराग सेवायोजनं, तत्र मॉकटेल इति उच्यते, वा शरबत वा सोडा कोक इत्यादि यद् उच्यते इदानीं। पुनश्च तत्र सूचिवाचक कर्माणि, तत्र सूत्रक्रीडा, प्रहेलिका, प्रतिमाला, द्रवचकयोगाः, पुस्तक वाचनं, नाटिका आख्यायन क्या प्रदर्शनम, तत्र वीणा वादनम, पुनश्च काव्य रस समस्या पूरणम, एवं प्रकारेण तत्र 64 कलानां विषये भवन्तः अत्र सम्यक् उक्तवन्तः। यदि अत्र जे सर्वे पुनश्च बहवः तत्र कामसूत्रस्य प्रणयिता वात्सायनस्य समयः तत्र 200 तः 600 AD इति भवन्तः उक्तवन्तः। तस्मिन् समये एतत् सर्वम् आसीत्। अर्थात् इदानीं यद् वयं विचारयामः, वयं किमपि नूतनम् आविष्कुर्मः, एतत् तु न, तत्तु वात्सायनस्य समये एव एतानि सर्वाणि कार्याणि वा सर्वाः कलाः आसन् इत्यत्र नास्ति सन्देहस्य लेशः। पुनश्च धातुवाद, मणिराग विज्ञानम्, आकर ज्ञानम्, वृक्षायुर्वेद योगः, पुनश्च पुष्प शकटिका निमित्त ज्ञानम्, पुनश्च जंत्र मात्रिका, धारण मात्रिका, एवं प्रकारेण क्रियाकलापः, चलितयोगः, अपि च बह्व्यः कलाः अपरः सन्ति। अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। यदि अत्र अस्माकं शोधछात्राः ये तावत् मार्गप्रदर्शकाः सन्ति, ते यदि वैज्ञानिकदृष्ट्या एषाम् उपरि गवेषणं करिष्यन्ति तर्हि अस्माकं भारतीय ज्ञान परम्परायाः अत्रैव साफल्यं भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। अस्तु, तर्हि अद्य ये अत्र संयोजिताः सन्ति, मन्ये समेषां महान् उपकारः भविष्यति इति हेतोः व्यासश्री परिवारपक्षतः भवतां साधुवादं कृतज्ञतां विनिवेदयामि, अपि च भवतां चरणकमलयोः नतिततिः पुनः एकवारं विज्ञापयामि। अस्तु, तर्हि मन्ये अद्य अस्माकं सभापतयः तत्र कार्यान्तरे व्यस्ताः सन्ति इति हेतोः ते अद्य नागमिष्यन्ति। ते अस्माकं कृते आशीर्वचनं प्रेषितवन्तः। अस्तु, वयं सर्वे कृतकृत्याः। तेषामपि अद्य अहं अभिवन्दनं करोमि। इदानीम् अहं पश्यामि अत्र भारतवर्षस्य विभिन्नेषु प्रान्तेषु अत्र विद्वांसः संयोजिताः सन्ति। न केवलम् अत्र भारतवर्षात् अपि च भारतात् बहिः अपि अस्माकं अत्र श्रोतारः, गवेषकाः, अपि च मार्गप्रदर्शकाः संयोजिताः सन्ति। यथा अतनु बन्धोपाध्याय महोदयः जर्मन्तः संयोजिताः सन्ति, बलभद्रकरन् महोदयाः, तत्र श्री ललिताराणी महोदयाः तिरुपतितः संयोजिताः सन्ति, डॉक्टर सुनेली देई महोदयाः,
गंगाधर मेहर विश्वविद्यालयतः फरीदा मोल्ला गगन चंद्र दे महोदय अत्र मेदिनीपुरतः संयोजिताः सन्ति। झारखण्डतः गतिकृष्ण पाणिग्राही महोदयः, गोकुलेन्द्र गोस्वामी महोदयः अत्र असमतः संयोजिताः सन्ति। हरिश्चंद्र रुद्रपादाः, पुनश्च अत्र नारायण नंबोदरी महोदयः केरलतः संयोजिताः सन्ति। प्रदीप कुमार बाग महोदयः अपि च रुणिमा शर्मा असमतः संयोजिताः सन्ति। अस्माकं सागरिका भगिनी असमतः संयोजिताः अस्ति। अस्य कार्यक्रमस्य ये निर्देशकाः उमाकान्त पण्डा महोदयाः अपि अत्र संयोजिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् बुद्धेश्वर षडङ्गी महोदयान् आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति अस्मिन् विषये यदि काचित् सूचना वर्तते तर्हि इदानीं ते उपस्थापयन्तु। आचार्यः। मन्ये अद्य अस्माकं समन्वयकाः अपि कार्यान्तरे व्यस्ताः सन्ति। तर्हि इदानीम् अहम् अनुरुन्धे गतिकृष्ण पाणिग्राही महोदय अत्र उमाकान्त पण्डा महोदय सन्ति। इदानीं ते शान्तिपाठं करिष्यन्ति। उमाकान्त पण्डा महोदय। हरि ओम श्री गुरुभ्यो नमः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। इदानीम् अस्माकं समन्वयकाः अत्र संयोजिताः सन्ति। यदि काचित् सूचना वर्तते तर्हि उपस्थापयन्तु। अस्तु, पश्यामः आगामिनि एवासरे काश्मीर सहभागं मुरेर्कृते व्याख्यानं भविष्यति। अस्तु, तर्हि इदानीं सर्वे अनम्यूट् कुर्वन्तु। विश्वकल्याणार्थं प्रार्थनां करिष्यामः। सर्वे संस्कृतम् जयतु भारत, जयतु व्यासाय, जयतु विज्ञानम्, जयतु अनुसन्धानम्। नमो नमः। सर्वेभ्यः नमो नमः।